ईशेतो जेत्वा वायवस्थदेवो वः सविता प्रार्पयतो श्रेष्ठतमाय कर्मणाप्यायध्वमग्न्याय इंद्राय भागं प्रजापतेरनमीवाय क्षमामावस्तेन एष तमागशंसु ध्रुवास्मिन् गोपदौ स्याद्भविर्यजमानस्य पशून् पाहे। ओम स्वस्ति नः इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारिक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम यौ भूतं च भव्यं च सर्वं यश्चादितिष्ठतेश्वर्यस्य च केवलं तस्मै ज्येष्ठाय ब्रह्मणे नमः स्वाहा। ओम स्वस्ति पन्थामनुचरेम सूर्या चन्द्रमसा विव पुनर्दत्ताग्नता जानता संगमे महे स्वाहा। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं वक्षेमाक्षभिर्यजत्राः स्थिरैरङ्गैः सुष्ठुवागुंसस्तनुर्भिर्विषेमहे देवहितं यदायुः स्वाहा। ओम आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासु अपरितास उद्भिदाः देवानो यथा सद्मिद्वृद्धे असन्नप्रायवो रक्षितारो दिवे दिवे। ओम यतो यताः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो अभयन्नाः पशुभ्यः स्वाहा।